संस्कृतव्यवहारसाहस्री दूरभाषा। हरिः ओम्। एतत् महेशमहोदयस्य गृहं किम्? एषा 351-7 संस्कृतभारत्याः कार्यालयः किम्? कः सम्भाषणं करोति? अहम् अरुणः वदामि। केन सह वक्तुम् इच्छति? लतया सह वक्तुम् इच्छामि। कृष्णः गृहे अस्ति किम्? क्षम्यतां, सः गृहे नास्ति। कृपया एतं सन्देशं तं सूचयति किम्? आम्, एकं क्षणं तिष्ठतु। तां दूरभाषां कर्तुं सूचयामि। भवतः दूरभाषासङ्ख्या का? क्षम्यताम्, असम्यक् संख्या। तस्य दूरभाषा व्यस्ता अस्ति। अस्माकं दूरभाषा निष्क्रिया अस्ति। किञ्चित् उच्चैः वदतु। स्थापयामि किम्? नमस्ते, संस्कृतव्यवहारसाहस्री। ह्यः बहुवारं दूरभाषां कृतवान्, कोऽपि न उन्नीतवान्। वयं बहिः गतवन्तः। कृपया मोहनम् आह्वयति किम्? अस्तु, श्वः पुनः दूरभाषां करिष्यामि। तस्याः समीपे मम दूरभाषासङ्ख्या नास्ति। दूरभाषासङ्ख्या निर्देशिका कुत्र अस्ति? दूरभाषाकेन्द्रस्य सङ्ख्या का? वाणिज्यम्। पलाण्डुमूल्यं किम्? 6 रूप्यकाणि प्रतिपादम्। नारङ्गफलानि सन्ति किम्? आम्, सन्ति। 12 किं मूल्यम्? 12 20 रूप्यकाणि। मह्यं 12 ददातु। 1 किलो मुद्गदालं ददातु। तण्डुलाः सम्यक् न सन्ति। एतत् बहु महार्हम् अस्ति। नमस्ते, संस्कृतव्यवहारसाहस्री। नीलदन्तफेनः अस्ति किम्? एतत् फेनकं मास्तु। शर्करां कियत् ददामि? 2 किलो ददातु। एतत् वस्त्रं कुत्र क्रीतवती? तस्मिन् आपणे वस्त्रवैविध्यं भवति। भवान् बहु मूल्यं वदति। एतत् पुस्तकम् अस्ति किम्? क्षम्यतां, सद्यः नास्ति। कदा लभ्यते? प्रायः दिनद्वयानन्तरम्। एतावता न्यूनमूल्येन अन्यत्र कुत्रापि न लभ्यते। 50 रूप्यकाणि स्वीकरोतु। न, तत्र विवादः नास्ति। मूल्यं निश्चितम्। कृपया प्राप्तिपत्रं ददातु। भवत्याः किम् आवश्यकम्? निमेषद्वयं तिष्ठतु, ददामि। पार्श्वापणे पृच्छतु। मम गणनां समापयतु भोः शीघ्रम्। नमस्ते, संस्कृतव्यवहारसाहस्री। उत्तमं नास्ति चेत् प्रत्यर्पयिष्यामि। गणनायां दोषं कृतवान्। 1 रूप्यकं न्यूनम् अस्ति। वातावरणम्। वायुः एव न वाति। किम् एषा उष्णता? किं भोः, भवान् स्वेदेन क्लिन्नः अस्ति। घर्मो घर्मः। आरात्रि वृष्टिः आसीत्। प्रातः आरभ्य एवमेव वृष्टिः। महती वृष्टिः।
यद्वा तद्वा वृष्टिः। अत्र वायुः सुष्ठु वाति। शैत्यमहो शैत्यम्। अद्य किञ्चित् शैत्यम् अधिकम्। ह्यः तत्र हिमपातः अभवत् इति श्रुतवान्। भवतः वृष्टिप्रावारकं मा विस्मरतु। समुद्रतटप्रदेशे झञ्झावातः अस्ति। भोजनम्। अद्य कः अल्पाहारः? अद्य कः प्रातराशः? नमस्ते। संस्कृतव्यवहारसाहस्री। पुनः सुपिष्टकं मास्तु भोः। अद्य अल्पाहारार्थम् उपमा अस्ति। अम्ब बुभुक्षा भवति। आगच्छतु परिवेषणं करोमि। पाकः सिद्धः किम्? मम तु अतीव बुभुक्षा। व्याघरणं कृतं चेत् पाकः सिद्धः एव। पाकः तदा एव सिद्धः। स्थालिकाः स्थापिताः किम्? सर्वे मिलित्वा एव भोजनं कुर्मः। एकं चषकम् आनयतु। हस्तौ प्रक्षालितवान् किम्? परिवेषणं कृतं, शीघ्रम् आगच्छतु। कियान् विलम्बः भोः, शीघ्रम् आगच्छतु। पाकः शीतलः भवति। आगच्छतु भोजनं कुर्मः। इदमिदानीं भोजनं समाप्तम्। आगच्छतु अस्माभिः सह भोजनं करोतु। मम भोजनम् अभवत्। अस्तु तर्हि केवलं पायसं वा स्वीकरोतु। नमस्ते। संस्कृतव्यवहारसाहस्री। पायसं मह्यं बहु अरोचत। अम्ब मह्यम् इतोपि आवश्यकम्। मम पिपासा अस्ति। चषके जलं पूरयतु। अन्नं बहु उष्णम् अस्ति। छोले व्यञ्जनं रुचिकरम् अस्ति। व्यञ्जने लवणं न्यूनम् अस्ति। अद्य किमपि रुचिकरं नास्ति। रोटिका आवश्यकी किम्? आम्, परिवेषयतु। मह्यम् अन्नम् इतोपि परिवेषयतु। तत् मरीचिकायाः उपसेचनं पुनः परिवेषयतु। आम्रस्य अवलेहः बहु कटु अस्ति। सूपः अस्ति किम्? अहं सारं न इच्छामि। मधुररोटिकां पुनः स्वीकरोतु। स्वल्पं परिवेषयतु, तावत् न आवश्यकम्। बहु परिवेशितवती। अधिकं नास्ति भोः। किं भोः, संकोचम् अनुभवति किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। निःसंकोचं भोजनं करोतु। संकोचः मास्तु, यत् आवश्यकं तत् पृच्छतु। न रोचते किम्? किं भोः, भवान् तु किमपि न खादति। अहं मधुरं न खादामि। दध्यन्नं परिवेषयामि किम्? तक्रम् इच्छति किम्? आम्ररसः बहु मधुरः। घृतं न परिवेशितवती। भवता वक्तव्यम् आसीत् खलु? एतस्य रुचिं पश्यतु। किञ्चित् शर्करां योजयतु, सम्यक् भवेत्। एतत् तिक्तम् अस्ति। अम्ब, मम एतत् मास्तु। भोजनं सम्यक् करोति चेत् मधुरं ददामि। स्थालिकायां यत् अस्ति तत् सर्वं समापनीयम्। एतत् मह्यं न रोचते। सम्यक् चर्वणं करोतु। किञ्चित् स्वीकरोतु। नमस्ते। संस्कृतव्यवहारसाहस्री। मास्तु, एतावत् पर्याप्तम्। अद्य मम मध्याह्नभोजनं विलम्बेन अभवत्।
अद्य पाकः रुचिकरः अस्ति। अद्य भूरि भोजनम् आसीत्। कः जलम् आवश्यकम् इति उक्तवान्? भोजनम् अरोचत किम्? आम्, बहु अरोचत। समयः। कः समयः? 1:00। तस्याः रेलयानं कदा आगमिष्यति? 3:00 आगमिष्यति। अहं 2:00 भवतः गृहम् आगच्छामि। 2:15 गृहतः प्रस्थानं कुर्मः। 5:30 वयं तत्र प्राप्स्यामः। 1:30 सः गृहे भविष्यति। कार्यक्रमस्य आरम्भः कदा? 5:45 इति उक्तवान्। 2.5 घण्टात्मकः कार्यक्रमः। नमस्ते। संस्कृतव्यवहारसाहस्री। 3:00, सपादचतुर्वादनं, 4:30, पादोनपञ्चवादनं, 5:03, 5:03, 10:03, 40:03। नमस्ते। संस्कृतव्यवहारसाहस्री। संस्कृतवार्ताः सायं 10:06। शाला 10:00 खलु? इतोपि यथेष्टं समयः अस्ति। यथार्थः समयः कः? सः 6:00 7:00 योगासनं करोति। 22:06 स्थानीयरेल्यानं गतं किम्? 35:4 मतगणना आरम्भः। रविवासरे कः दिनाङ्कः? रविवासरे 24तमदिनाङ्कः। 15 दिनाङ्के कः वासरः? भवतः शाला कदा आरब्धा? भवतः जन्मदिनाङ्कः कः? रात्रौ 1:15 सा वार्ता आगता। समये आगच्छतु। पितरः पुत्राः च। अम्ब, अहं क्रीडितुं गच्छामि। शीघ्रं प्रत्यागच्छतु। नमस्ते। संस्कृतव्यवहारसाहस्री। बहु विलम्बेन मा आगच्छतु। पितः, अत्र भवतः हस्ताङ्कनम् आवश्यकम्। तत् अत्र आनयतु। भवता बहु एव न्यूनाः अङ्काः प्राप्ताः एतस्यां परीक्षायाम्। शिक्षकः सम्यक् न पाठयति एव। भवान् मां पूर्वं किमर्थं न उक्तवान्? किम् अभवत्? किमर्थं रोदनम्? एषः सोपानतः पतितवान्। अम्ब, अत्र वेदना भवति। आगच्छतु, औषधं लेपयामि। गत्वा शयनं करोतु। एतानि वस्त्राणि परिवर्तयतु। अम्ब, मम समवस्त्रं कुत्र अस्ति? कपाटिकायां पश्यतु। पितः, मम कृते एतादृशं क्रीडनकम् आवश्यकम्। अस्तु, पश्यामः। अम्ब, वेणीबन्धं करोतु, शालायाः विलम्बः भवति। स्नानं कृतवान् किम्? हस्तौ सम्यक् प्रक्षालयतु। नमस्ते। संस्कृतव्यवहारसाहस्री। प्रथमं शिरोमार्जनं करोतु। आर्द्रवस्त्रं मा धरतु। युतकस्य कुड्मान् योजयतु। गृहपाठः समाप्तः किम्?
तर्हि प्रथमं गृहपाठं समापयतु। भोजनसमये आह्वयामि, गच्छतु इदानीम्। अम्ब, अद्य विद्यालये किम् अभवत् जानाति किम्? वदतु भवती। शालास्यूतं स्वस्थाने स्थापयतु। भवान् उत्तमः बालः। भवान् एतावत् पर्यन्तं कुत्र आसीत्? अत्रैव आसम्। मित्रेण सह गतवान् आसम्। अध्ययनं किमपि नास्ति किम्? परीक्षारम्भः कदा? पितः, मम एकं नूतनं युतकम् आवश्यकम्। गतसप्ताहे एकं क्रीतवान् खलु? निखिल, आपणतः कतिचन वस्तूनि आनयति किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। वस्तूनि स्वस्थाने स्थापनीयानि इति कतिवारम् उक्तवती? अद्य महाविद्यालयं न गच्छति किम्? न, अद्य सर्वे मिलित्वा विजयस्य गृहं गच्छामः। किं निमित्तम्? परीक्षायां तस्य प्रथमक्रमाङ्कः आगतः, अतः सः भोजनम् अस्ति। अम्ब, मम सख्याः दूरभाषा आगता आसीत् किम्? न, अद्य कस्यापि दूरभाषा न आसीत्। रजकः वस्त्राणि नीतवान् किम्? वस्त्राणि शुष्कयितुं प्रसारयतु। अद्यतन दिनपत्रिका कुत्र अस्ति? पितरम् एकवारम् आह्वयतु। एतत् शाकं कर्तयति किम्? कृपया एतत् क्षिपतु। एकम् आसन्दम् आनयति किम्? एतत् किञ्चित् कालं गृह्णातु। दीपं ज्वालयतु। दीपं निर्वापयतु। कोलाहलं मा करोतु। द्वारे कः अस्ति इति पश्यति किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। सन्ध्या आगतवती, द्वारम् उद्घाटयतु। अहं महाविद्यालयं गच्छामि। यानं वेगेन मा चालयतु। पितः, श्वः तत्र गमिष्यामः किम्? तद्विषये मातरं पृच्छतु। भवान् किं कुर्वन् अस्ति? भवती अत्रैव उपविशतु। मम प्रत्यागमनपर्यन्तम् अत्रैव प्रतीक्षां करोतु। भवान् जलदेयकं पूरयितुं गच्छति किम्? मह्यं धनं ददातु। एतावत् न पर्यन्तम्। पितः, अद्य परीक्षाशुल्कं दातव्यम् अस्ति। द्वारं पिदधातु। अवहितमनसा करणीयम्। श्रद्धया करणीयम्। इतः परम् एवं न कर्तव्यम्। भवान् वृथा कालहरणं करोति। पतिपत्न्यौ, अद्य किञ्चित् पूर्वं गृहम् आगच्छति किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। किमर्थं? कः विशेषः? सुमेधायाः गृहं गन्तव्यमस्ति। सायम् आगमनसमये शाकानि आनयति किम्? अद्य न शक्यते। पाकवस्तूनां सूचीम् आपणिकाय ददातु। रविवासरे तान् आह्वयामः किम्? कुञ्चिकां पार्श्वगृहे दत्त्वा गच्छामि। भवती 6 वादने तत्र प्राप्नोति तर्हि? अद्य अहं विलम्बेन गृहम् आगमिष्यामि। विनयः इतोपि गृहं न आगतवान् किम्?
अद्य कार्यालये बहु वस्तुता आसीत्। वित्तकोषगमनं नाभवत् एव अद्यापि। प्रवीणः श्वः आगमिष्यामि इति उक्तवान्। विद्युद्देयकम् आगतम् अस्ति। तण्डुलाः समाप्तप्रायाः सन्ति। अद्य वेतनं लब्धम्। परीक्षायां पुष्करस्य उत्तमगुणाः नागताः। नमस्ते। संस्कृतव्यवहारसाहस्री। एकवारं वयं शिक्षकेन सह मिलामः। अग्रिमसप्ताहे गमिष्यामः। एकचषकं चायं करोति किम्? मिश्रकं सम्यक् कारितवान् अस्मि। एतानि वस्तूनि तत्र स्थापयति किं भवान्? एतत् युतकं समीकरोति किं भवान्? अद्य मार्गे यातायात अवरोधः आसीत्। श्वः बसयानचालकानां कार्यावरोधः भविष्यति। परश्वः सर्वकारीयविरामः भविष्यति। ग्रीष्मविरामे कुत्रापि गमिष्यामः। अजयस्य कृते कतिचन वस्तूनि क्रेतव्यानि सन्ति। पितामही दूरभाषां कृतवती। पितामहस्य पत्रम् आगतम् अस्ति। भवत्याः कृते दूरभाषा अस्ति। इदानीम् अपि स्नानं न कृतवान् किम्? तथा किमर्थं वदति? नमस्ते। संस्कृतव्यवहारसाहस्री। अवश्यं स्मित्वा आनयतु। तस्याः किम् आवश्यकम् इति पश्यति किं भवान्? तस्मै औषधम् आनेतव्यम् अस्ति। श्वस्तननाट्यप्रयोगस्य प्रवेशकानि आनीतवान् अस्मि। किं साहाय्यम् आवश्यकम् इति वदतु। एतां स्थालिकां क्षालयति किम्? एतत् अद्य क्रीतवान्। तत्र सर्वे आगतवन्तः आसन्। भवान् अजयं पाठशालातः आनयति किम्? अहं भवत्या सह एव आगमिष्यामि। दुग्धार्थं धनं दातव्यमस्ति। रजकाय वस्त्राणि दत्तवान्। मया दिनद्वयं कानपुरं गन्तव्यम् अस्ति। भवती कदा प्रत्यागमिष्यति? कार्यक्रमः सम्यक् आसीत् खलु? आम्, सा सम्यक् गायति। नमस्ते।